ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णिकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ फालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ मूषिकवाहनाय नमः। ॐ मोदकहस्ताय नमः। ॐ चामरकर्णाय नमः। ॐ विलम्बितसूत्राय नमः। ॐ वामनरूपाय नमः। ॐ ईश्वरपुत्राय नमः। ॐ वरसिद्धिविनायकाय नमः। ॐ ब्रह्मनिष्ठाय नमः। ॐ इति श्रीगणपतिनामावली समाप्ता।